अथ चतुर्नवतितमः सर्गः। दीर्घकालोषितस्तस्मिन् गिरौ गिरिवरप्रियः वैदेय्या प्रियमाकाङ्क्षन् स्वं च चित्तं विलोभयन् अद्य दाशरथिश्चित्रं चित्रकूटमदर्शयत् भार्यामवरशङ्काशः शचीमिव पुरन्दरः। न राज्यभ्रंशनं भद्रे न सुहृद्भिर्विना भवः मनो मे बाधते दृष्ट्वा रमणीयमिदं गिरिम्। पश्ये मम चलं भद्रे नानाद्विजगणायुतं शिखरैः खमिमोद्विद्धैर्धातुमद्भिर्विभूषितम्। केचित् रजतशङ्काशाः केचित् क्षतजसन्निभाः पीतमाञ्जिष्ठवर्णाश्च केचिन्मणिवरप्रभाः पुष्पार्ककेतकाभाश्च केचिज्ज्योतिरसप्रभाः विराजन्ते जलेन्द्रस्य देशाधातुविभूषिताः। नानामृगगणैर्द्वीभितरक्षुरिक्षगणैर्वृतः अदुष्टैर्भात्ययं शैलो बहुपक्षिसमाकुलः। आम्रजं रसनैर्लोध्रैः प्रियालैः पनसैर्धवैः अङ्कोलैर्भव्यतिनिशैर्बिल्वतिन्दुकवेणुभिः काश्मर्यारिष्टवर्णैर्मधुकैस्तिलकैरपि बदर्यामलकैर्नीपिर्बेत्रधन्वनबीजकैः पुष्पवद्भिः फलोपेतैश्छायाबद्भिर्मनोरमैः एवमादिभिराकीर्णः श्रियं पुष्यत्ययं गिरिः। शैलप्रस्थेषु रम्येषु पश्येमान् कामहर्षणान् किन्नरान् द्वन्द्वशो भद्रे रममाणान् मनस्विनः। शाखावसक्तान् खड्गांश्च प्रवराण्यम्बराणि च पश्य विद्याधरस्त्रीणां क्रीडोद्देशान् मनोरमान्। जलप्रपातैरुद्भेदैर्निष्पन्दैश्च क्वचित् क्वचित् श्रवद्भिर्भात्ययं शैलः श्रवन्मद इव द्विपः। गुहासमीरणो गन्धान् नानापुष्पभवान् बहून् घ्राणतर्पणमभ्येत्य कं नरं न प्रहर्षयेत्। यदीह शरदो नेकास्त्वया सार्धमनिन्दिते लक्ष्मणेन च वत्स्यामि नमां शोकः प्रदर्शति। बहुपुष्पफले रम्ये नानाद्विजगणायुते विचित्रशिखरे ह्यस्मिन् रतवानस्मि भामिनी। अनेन वनवासेन मम प्राप्तं फलद्वयं पितुश्चानिर्ण्यता धर्मे भरतस्य प्रियं तथा। वैदेहि रमसे कच्चित् चित्रकूटे मया सह पश्यन्ति विविधान् भावान् मनोवाक्काय सम्मतान्। इदमेवामृतं प्राह राज्ञराजर्षयः परे वनवासं भवार्थाय प्रेत्य मे प्रपितामहाः। शिलाः शैलस्य शोभन्ते विशालाः शतशोभितः बहुला बहुलैर्वर्णैर्नीलपीतासितारुणैः। निशिभान्त्यचलेन्द्रस्य हुताशनशिखा इव ओषध्यः स्वप्रभालक्ष्या भ्राजमानाः सहस्रशः।
केचित् क्षयनिवादेशाः केचिदुद्यानसन्निभाः केचिदेकशिलाभान्ति पर्वतस्यास्य भामिनी भित्वेव वसुधाम्भादि चित्रकूटः समुत्थितः चित्रकूटस्य कूटोऽयम् दृश्यते सर्वतः शुभः कुष्ठस्थ गरपुन्नाग भूर्जपत्रोत्तरच्छदान् कामिनां स्वास्तरान् पश्य कुशेशयदलायुतान् मृदिताश्चापबिद्धाश्च दृश्यन्ते कमलश्रजः कामिभिर्वनिते पश्य फलानि विविधानि च बस्वौकसारां नलिनी मतीत्यैवोत्तरान् कुरून् पर्वतश्चित्रकूटोऽसौ बहुमूलफलोदकः इमं तु कालं वनिते बिजिह्रिवाम् इमं तु कालं वनिते बिजर्हिवाम् त्वया च सीते सह लक्ष्मणेन रतिं प्रपत्स्ये कुलधर्मवर्धिनीं सतां पथि स्वैर्नियमैः परैः स्थितः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे चतुर्नवतितमः सर्गः